सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं वीप्सितानां नमामि सोमेशं वेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि विश्वस्य हिते रतं तं नमामि रूपामि बहु निधत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं ययेच्छ पञ्चामृतैर्गन्धसुधूपदीपै विचित्रपुष्पैर्विविधैशमन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोमहं नमामि